नमस्ते सुप्रभातम्। आरम्भः मङ्गलेन आरम्भः अस्माकं पञ्चतन्त्रपठनम्। ॐ ब्रह्मा रुद्रकुमार हरिवर्णयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यौ सरस्वती दधियुगनगाः वायुर्विभुजङ्गाः सिद्धानद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः त्वं तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रैः पञ्चभिरेतच्चकार सुमनोहरं शास्त्रम् अस्माकं अनुवर्तयामः अस्माकं पठनं गतवर्गे वयं अत्र पठन्तः आस्म अत्र अ, हा, क्षमं अस्तु अस्तु एवम् अत्र अस्ति अत्र अत्र तर्हि अथ एवं जल्पतां तेषां चित्राङ्गः नाम हरिणः ते त्रयः तत्र जल्पन्तः सन्ति किल तत्रैव जल्पतां तेषां त्रयाणाम् इत्युक्ते के ते त्रयः मित्राः मित्राणि इत्युक्ते लघुपतनकः पुनः मन्तरकः हिरण्यकः इति त्रयः इदानीं चित्राङ्गः नाम हरिणः लुब्धकेन त्रासितः लुब्धकत्रासितः तस्मिन्नेव सरसि प्रविष्टः अथ आयान्तं ससम्भ्रमः हिरण्य हरिणः ससम्भ्रमः आसीत् इति भयान्वितः ससम्भ्रमः इति भयभीतः अथ आयान्तं ससम्भ्रमम् अवलोक्य लघुपतनकः वृक्षम् आरूढः हिरण्यकः अपि निकटवर्तिनं शरस्तम्भं प्रविष्टः तत्र तृणसमूहं यत्र भवति अ, दीर्घतृणं लं तत्र हिरण्यकः अपि प्रविष्टः धावन् प्रविष्टः मन्तरकः अपि सलिलाशयम् आस्थितः सर्वे अपि अ, यथा स्थानं यथा योग्यं तथा सुरक्षितस्थानं गतवन्तः इति भयभीतः सर्वे इति कारणं यदि किमपि अपायः भवेत् कोऽपि अपायः भवेत् वनं किल निबिडं निबिडं वनं किल अथ लघुपतनकः मृगं सम्यक् परिज्ञाय मृगं सम्यक् परिज्ञाय मन्तरकम् उवाच एहि एहि सखे मन्तरक मृगः अयं तृषार्तः अत्र समायातः सरसि प्रविष्टः तृषार्तः अतः सरसि प्रविष्टः इति लघुपतनकः मृगं दृष्ट्वा मन्तरकं वदति तस्य शब्दोऽयं न मानुषसम्भवः एतादृशशब्दः किञ्चित् नूतनमस्ति इति मानुषसम्भवः इत्युक्ते अत्र कोऽपि मनुष्यः न भवेत् पार्श्वे तत् श्रुत्वा मन्तरकः देशकालोचितमाह भो लघुपतनक यथा अयं मृगः दृश्यते कथमस्ति मृगः इत्युक्ते प्रभूत प्रभूतम् उच्छ्वासम् उच्छ्वासम् इत्युक्ते इति अन्तः अन्तः यदा वायु अन्तं स्वीकुर्मः तथा निःश्वासम् इत्युक्ते बहिः किल उच्छ्वास निश्वासम् उच्छ्वासम् उद्वहन् उद्भ्रान्तदृष्ट्या पृष्ठतः अवलोकयति इदानीम् उच्छ्वास निश्वासं कृत्वा उद्वहन् तथा उद्भ्रान्तदृष्ट्या इत्युक्ते न केवलं भ्रान्त उद्भ्रान्त इत्युक्ते इतोपि अधिकं तादृशदृष्टिः भवति पुनः पृष्ठतः अवलोकयति यदा धावन् भवति अग्रे तदा पृष्ठतः अवलोकयति तादृशधावनं तृषार्तः
एषः न इति वदति। तन्न तृषार्तः एषः इति वदति। एषः मृगः तथा तृषार्तः न। किमर्थं चेत् प्रभूतमुच्छ्वासम् इति कृत्वा उद्वहन् उद्वहति अपि। उद्भ्रान्तं दृष्ट्या अपि भिन्नमस्ति। अ, धावनमपि भिन्नमस्ति। श्वासमपि भिन्नमस्ति। एतत् सर्वं दृष्टि अपि भिन्नमस्ति। एतत् दृष्ट्वा अहं चिन्तयामि, पुनः पृष्ठतः अपि अवलोकयति हरिणः। एतत् सर्वं दृष्ट्या अहं मन्ये तत् न तृषार्तः एषः इति मन्त्रकः वदति। अ, हरिणं मृगं दृष्ट्वा हरिणं तस्य तस्य हरिणः तस्य नाम चित्रांगः। चित्रांगः तस्य नाम। तर्हि एवं निश्चयं करोति एषः मन्तरकः, नूनं लुब्धकत्रासितः। इदानीं लुब्धकः व्याधः समीपे भवेत् निश्चयेन इति वदति। अपायः समीपम् इति वर्तते इति वदति एषः। तत् ज्ञायताम् अस्य पृष्ठे लुब्धकाः आगच्छन्ति न वा इति। इदानीं किं वदति, ज्ञायताम् इत्युक्ते परिशील्य जानन्तु भवन्तः सर्वे, अस्य पृष्ठे लुब्धकाः आगच्छन्ति वा न वा। इदानीं लुब्धकाः व्याधाः मृगार्थं धावन्तः तत्र आगच्छन्ति वा न वा इति पश्यन्तु इति मन्तरकः वदति। तत् ज्ञायताम् अस्य पृष्ठे लुब्धकाः आगच्छन्ति वा न वा इति। आगच्छन्ति न वा इति। आम्, इत्युक्ते अत्र अ, ज्ञायताम् अस्य पृष्ठे लुब्धकाः आगच्छन्ति is the sentence. You look at the formation here, sentence formation for our benefit of Sambhashana Samarthya Saukaryartham, Kaushalyartham api. पृष्ठे लुब्धकाः आगच्छन्ति इति अस्ति किल। इदानीं निश्चयः अस्ति किल। इत्युक्ते तादृश संज्ञानि सन्ति। the signs are there. पृष्ठे लुब्धकाः आगच्छन्ति। Is it not? We say that also, right? In our languages also. Is it not true? So this kind of expressions are also very good for us in our daily life. Like पृष्ठे लब्धकाः आगच्छन्ति न वा, न वा इति बहुधा अस्माकमपि उपयोगे भवतु इति मम आशा अस्ति। न वा इति एतादृशवाक्यानि अस्माकमपि जीवने उपयोगं कर्तुं वयं शक्नुमः न वा। So like that, this is an example of that. उक्तं च भयत्रस्तः नरः श्वासं प्रभूतं कुरुते मुहुः। भयत्रस्तः नरः कथं भवति, श्वासं कथं करोति, प्रभूतं कुरुते मुहुः। मुहुः इत्युक्ते भूयः। मुहुः मुहुः इत्युक्ते पुनः पुनः। भूयः इत्युक्ते अपि अधिकम् अधिकं पुनः। मुहुः भूयः पुनः समानार्थकशब्दानि शब्दाः। दिशः अवलोकयतु एव न स्वास्थ्यं व्रजति क्वचित्। दिशः अवलोकयति नरः, कोऽपि मनुष्यः किं करोति, यदा भयत्रस्तः भवति तदा किं करोति, श्वासं प्रभूतं कुरुते मुहुः, दिशः अपि अवलोकयति एव। स्वास्थ्यं व्रजति वा इत्युक्ते सुखेन निर्वृत्तिः यथा भवति तथा वदति वा, तथा करोति वा, कुरुते वा तथा इत्युक्ते न स्वास्थ्यं व्रजति क्वचित्। क्वचित् इत्युक्ते क्वचित् अपि तथा न भवति। भयत्रस्तः नरः श्वासं प्रभूतं कुरुते मुहुः, दिशः अवलोकयति एव न स्वास्थ्यं व्रजति क्वचित्। एवं विष्णुशर्मा तान् बालान् त्रीन् इत्युक्ते युवराजान् राजपुत्रान् एतादृशनीतिशास्त्रं बोधयति। इत्युक्ते कदा भयं भवति, तत् कथं ज्ञायते, नीतिशास्त्रे एतादृश भावप्रकटनं, भावान् सर्वान् वयं परिज्ञाय कथं वयं ज्ञास्यामः, एतत् सर्वमत्र ज्ञानं भवति।
पुनः लोके अपि अस्माकं बुद्धेः प्रयोजनं किं? तत् भावप्रकटनस्य अवगमनमेव बुद्धेः प्रयोजनम् इत्यपि वदति अस्मिन् नीतिशास्त्रे। इत्युक्ते बुद्धेः प्रयोजनं किम् इति अपि आसीत्, पूर्वं वयं पठितवन्तः। एवमस्ति। तत् श्रुत्वा इदानीम् एतत् कः वदति? मन्त्रकः वदति किल। भयत्रस्तः नरः श्वासं प्रभूतं कुरुते, दिशः अवलोकयति एव, न स्वास्थ्यं व्रजति क्वचित्। इत्युक्ते इदानीं सुखेन न तिष्ठति क्वचित् अपि। तर्हि तत् श्रुत्वा चित्राङ्गः किं वदति? मन्तरकस्य वचनं श्रुत्वा चित्राङ्गः हरिणः किं वदति? भो मन्तरक, सम्यक् ज्ञातं त्वया इति वदति। ज्ञातं त्वया सम्यक्, मम त्रासकारणम् इति वदति। भो मन्तरक, सम्यक् ज्ञातं त्वया किं मम त्रासकारणं, मम भयकारणं, कारणं सम्यक् ज्ञातम्। अहं लुब्धकशर, लुब्धकशर, शर इत्युक्ते बाण, प्रहारात्, प्रहारात् बाणप्रहारात् उद्धारितः, उद्धारितः इत्युक्ते यत्र कुत्रापि तत्र उपायः अपायः अस्ति, तस्मात् उद्धारितः इत्युक्ते बहिरागतः, बहिरागतः। पुनः कष्टेन, कृच्छ्रेण अत्र समायातः, अत्र आगतः, कृच्छ्रेण बहु कष्टेन अत्र आगतः। मम समूहं, मम यूथं, यूथः इत्युक्ते समूहः, मम समूहमपि तैः लुब्धकैः विनाशितं। ते व्यापादितम् इत्युक्ते मारितं, मरणं यथा भवति तथा भविष्यति इति भयम् अस्ति तस्य। तैः इत्युक्ते व्याधैः, लुब्धकैः, तैः लुब्धकैः व्यापादितं भविष्यति, शीघ्रमेव ते सर्वं मम यूथं मरणं यथा प्राप्नुवन्ति तथा व्याधाः करिष्यन्ति। अतः तत् इत्युक्ते तस्मात् कारणात् शरणागतस्य मम इत्युक्ते अहमिदानीं शरणागतः, अहमिदानीं शरणागतः, मम शरणागतस्य दर्शय किञ्चित् स्थानं यत् लुब्धकानाम् अगम्यम्, यत्र लुब्धकाः न आगच्छन्ति तत् स्थानं किञ्चित् भवति चेत् कृपया दर्शयन्तु, तत्र अहं गत्वा निर्भयं तत्र स्थास्यामि इति वदति सः क्षम्यतां चित्राङ्गः। तत् शरणागतस्य मम दर्शय किञ्चित् अगम्यं स्थानं लुब्धकानां, यत्र लुब्धकानाम् अगम्यं भवति तत् स्थानम् अहं गन्तुम् इच्छामि इति वदति। तत् श्रुत्वा तदाकर्ण्य मन्तरकः वदति, भो चित्रांग, श्रूयतां नीतिशास्त्रम् नीतिशास्त्रं श्रूयताम् इति वदति। इत्युक्ते यत्र यत्र मुख्यम् अस्ति, सुभाषितमस्ति, तत्र तत्र नीतिशास्त्रं भवति। इदानीं मन्त्रकः वदति, द्वौ द्वौ उपायौ इह प्रोक्तौ, द्वौ उपायौ, उपायद्वयम् अत्र प्रोक्तं भवति। द्वौ उपायौ इह प्रोक्तौ, विमुक्तौ शत्रुदर्शने इत्युक्ते अ, विमुक्तिः, विमुक्तिः भवति तत्र सप्तमी विभक्ति विमुक्तौ इत्युक्ते यदा विमुक्तिः भवति तदा उपायद्वयं प्रोक्तम् अस्ति इति अर्थः अस्ति। कदा? शत्रुदर्शने, शत्रुदर्शने विमुक्तिः आवश्यकं किल। शत्रुदर्शने यदा विमुक्तिः आवश्यकं भवति तदा द्वौ उपायौ प्रोक्तौ। कौ द्वौ उपायौ? एकं तु हस्तयोः चालनात् विमुक्तिः भवति, हस्तयोः चालनात् एकः एकः उपायः, हस्तयोः चालनम् इति एकः उपायः। द्वितीयः उपायः पादवेग, पादवेगं, पादौ यथा वेगौ भवति इत्युक्ते धावनं, पाद पादवेगजः उद्भवः, पादवेगात् उद्भवति यत् उपायः भवति तत् द्वितीयः।
इत्युक्ते हस्तचलनं वा पादचलनं वा इति उपायद्वयमस्ति। अत्र अर्थः भवन्तः जानन्ति एव। एकः अर्थः तु हस्तयोः चालनम् इत्युक्ते तत्र युद्धम् इति। पादवेगजः इत्युक्ते यथा यथा उपायः अग्रे न भवेत् तथा पाद पद्भ्यां वेगमपि तथा उद्भवं वेगजः इत्युक्ते ततः उद्भवः उपायः अपि द्वितीयः उपायः इति अस्ति। एवं द्वौ उपायौ इह प्रोक्तौ विमुक्तौ शत्रुदर्शने हस्तयोः चालनात् एकः उपायः, द्वितीयः पादवेगजः इति उपायद्वयम्। तद् गम्यतां शीघ्रं सघनं वनम्, अति घनं वनं, निबिडं वनं यत्र भवति तत् तत् गम्यतां शीघ्रम् इति वदति। शीघ्रं गम्यताम् इत्युक्ते किं? तत्र पादवेगजः उपायः किल, शीघ्रं गम्यताम् द्वितीयः उपायः अत्र भवति। यावत् अद्यापि न आगच्छन्ति ते दुरात्मनः लुब्धकाः, अद्यापि न आगच्छन्ति तादृशस्थानं तत् दर्शयन्ति, तत् मन्त्ररः दर्शयति। अत्रान्तरे इत्युक्ते अस्मिन्नेव अवसरे अत्रान्तरे लघुपतनकः सत्वरम् अभ्युपेत्य उवाच, इत्युक्ते तत्र आगत्य, अभ्युपेत्य इत्युक्ते आगत्य, सत्वरम् इत्युक्ते शीघ्रम्, एतदपि पश्यन्तु सत्वरं। भूमन्तरक गताः ते लुब्धकाः। इदानीं किञ्चित् कालानन्तरं ते जानन्ति किल, विशिष्य काकः जानाति गताः ते लुब्धकाः इति दृष्ट्वा स्वगृहोन्मुखाः ते इत्युक्ते स्वगृह उन्मुखाः। उन्मुखाः इत्युक्ते तस्यां दिशि ते चलन्ति इति। स्वगृह उन्मुखाः प्रचुरमांसपिण्डधारिणः। यदा प्रचुरं मांसपिण्ड प्राप्नुवन्ति तत् धृत्वा तत् स्वीकृत्य ते गृहं गच्छन्ति इति। प्रचुर किमपि भोजनं तेषां प्रचुरमांसपिण्डधारिणः ते इदानीम् अतः ते किं कुर्वन्ति, स्वगृह उन्मुखाः भवन्ति, अतः ते गताः इति वदति लघुपतनकः। तत् चित्रांग, तत् इत्युक्ते तस्मात् कारणात्, हे चित्रांग संबोधनविभक्ति, त्वं विश्रब्धः विना वनात्। विश्रब्धः इत्युक्ते किं? भयरहितः इत्युक्ते निर्वृतः इत्युक्ते सुखेन। त्वं विश्रब्धः वनात् बहिः आगच्छतु इति वदति। इदानीं निबिडगणं यत्र अधिकम् अधिकं निबिडं भवति, वृक्षाः अपि बहु बहवः भवन्ति, तस्मात् वनात् बहिः भव इति वदति। ततः ते चत्वारः अपि मित्रभावम् आश्रिताः। बहु सुन्दरमस्ति तत्। इदानीं ततः ते चत्वारः अपि मित्रभावम् आश्रिताः भवन्ति। तस्मिन् सरसि इत्युक्ते पार्श्वे सरः अस्ति किल, तस्मिन् सरसि मध्याह्नसमये वृक्ष वृक्षछायायाः अधः, ते कुत्र? मध्याह्नसमये तस्मिन् सरसि वृक्षछायायाः अधः, अधस्तात्, अधस्तात् इत्युक्ते तस्मात् तस्मात् स्थलात्, अधस्तात् इत्युक्ते तत्र इति अर्थः। अधः तत्र सुभाषितगोष्ठी सुखम् अनुभवन्तः सुखेन कालं नयन्ति। अत्र पश्यन्तु, ततः ते चत्वारः अपि मित्रभावम् आश्रिताः, एतत् स्पष्टमस्ति। तस्मिन् सरसि मध्याह्नसमये वृक्षछायायाः अधस्तात् सुभाषितगोष्ठी, कथं सुखम् अनुभवन्तः ते इत्युक्ते कथं ते सुखेन कालं नयन्ति इत्युक्ते सुभाषितगोष्ठी कृत्वा।
इदानीं वयमपि तथैव कुर्मः। किञ्चित् मध्याह्नसमयः नास्ति, किञ्चित् अत्र स्तरः नास्ति, परन्तु अस्माकं तु प्रातःकालं वा मध्याह्नं वा सायङ्कालं वा सर्वदा सुभाषितगोष्ठी एव अस्माकम्। एवमस्ति इत्युक्ते यत्र सुखेन कालं नयामः तत्र वयं गच्छामः इति किल। अतः अस्माकं कार्यमपि तथैव अस्ति इदानीम्। अथवा युक्तमेतत् उच्यते सुभाषितरसास्वाद। इत्युक्ते इदानीं सुभाषितं यत्र शृण्मः तत्र रसः भवति। तादृश तादृशरसास्वादनं यत्र भवति, रसास्वाद बद्ध रसास्वाद बद्ध रोमांच कंचुकाः विनापि आ, विनापि संगमं स्त्रीणां सुधियः सुखमास्ते। इत्युक्ते समूहः आनन्दं यथा अनुभवन्ति तथा आनन्दम् अनुभवन्ति जीवने इति वदन्ति ते। स्त्रीपुरुषसङ्गमात् अपि आनन्दम् इति अत्र वदति एषः कविः। सुखम् आसते, ते सुखम् आसते इति अस्ति। सुभाषितभय अत्र पश्यन्तु, एतत् मुख्यमस्ति, अतः एव अहं किञ्चित् मया एतत् प्रकाशितम् इतोपि। सुभाषितभयद्रव्यसङ्ग्रहं क्षम्यतां, सुभाषितमय सुभाषितमयं द्रव्यसङ्ग्रहं न करोति यः स तु सः जनः प्रस्तावयज्ञेषु कां प्रदास्यति दक्षिणाम् इति प्रश्नः वदति। कां दक्षिणां प्रदास्यति, तत्र किञ्चित् अस्माकं पद पदज्ञानम् अधिकं भवेत् इति कारणात् अत्र दर्शयामि किञ्चित्। अत्र पश्यन्तु, सुभाषितरसास्वादबद्धरोमाञ्चकञ्चुकाः इत्युक्ते सुभाषितरसास्वादात् सञ्जातरोमाञ्च कञ्चुकेन आबद्धदोहाः। सुभाषितरसास्वादेन बद्धरोमाञ्चकञ्चुकः यः ते बद्धदेहाः इति, कञ्चुकेन आबद्धदेहाः सुधियः विद्वांसः इति अस्ति। पुनः सुभाषितमयद्रव्यसङ्ग्रहम् इत्युक्ते सुभाषितरूपद्रव्यसङ्ग्रहं प्रस्तावयज्ञेषु इत्युक्ते रूपेषु यज्ञेषु सम्पुटिका सुभाषितश्लोकमञ्जूषा इति अस्ति। मञ्जूषा तादृशं इति अत्र इदानीं सुभाषितमय द्रव्यसङ्ग्रहं न करोति यः यज्ञः भवति। यज्ञः बहुविधयज्ञः भवति। इदानीं यदा प्रस्तावयज्ञेषु इत्युक्ते अस्माकं प्रस्तावनं भवति, विविध वाक् विनिमयं भवति, विचारविनिमयं भवति यत्र, तत्र यदि वयं सुभाषितज्ञानं सम्पादयामः तदा वयं किं कर्तुं शक्नुमः। इदानीं ज्येष्ठानां मेलनं भवति अथवा कार्यविषये मेलनं भवति अस्माकं, तदा किं भवति, प्रस्तावयज्ञः भवति। इत्युक्ते प्रस्तावविनिमयं विचारविनिमयं भवति, तदपि यज्ञः एव, यत्र सर्वेषां जनानां लाभः किम् इति वयं कार्यं कुर्मः किल। इत्युक्ते कदाचित् कुटुम्बविषये, कदाचित् बन्धुवर्गविषये, कदाचित् कार्यालयसमूहविषये, कर्मकरसमूहविषये, तत्र प्रस्तावयज्ञेषु यदि सुभाषितानि न जानन्ति, कश्चित् न जानाति, तर्हि किं वदति सः इति अत्र आशयः। कां दक्षिणां प्रदास्यति, यज्ञे किमपि दक्षिणं दातव्यं किल, यज्ञे अपि। अतः यदि धनं नास्ति चेत् किम् एकमपि कायिन् न ददाति किल, एकमपि। अतः
सुभाषितमयद्रव्यम् अतिमुख्यम् इति एषः कविः वदति अस्माकं कृते। इत्युक्ते तत् ज्ञात्वा पुनः वयं यत्र कुत्रापि गच्छामः तत्र विचारविनिमयं वयं वक्तुं शक्नुमः। इत्युक्ते वक्तारः वयं भवामः, वाक्पटवः अपि वयं भवामः इति अत्र अर्थः अस्ति, श्लोकस्य अर्थः अस्ति। अस्तु अग्रे। तथा च सकृदुक्तं न गृह्णाति स्वयं वा न करोति यः यस्य सम्पुटिका नास्ति कुतः तस्य सुभाषितम् इति अस्ति। इदानीं अत्र यथा पूर्वं वयं दृष्टवन्तः सम्पुटिका इत्युक्ते मञ्जूषा, तत्र टेबल् लिस्ट् इत्यादिकम् अस्माभिः करणीयम् इत्यपि वदति तत्। इत्युक्ते यत् यत् सुभाषितम् अस्माकम् उत्तमम् इति भवति तत्तत् वयं क्वचित् लिखामः, क्वचित् अस्माकं नोट्स् मध्ये क्वचित् लिखामः इति वदति। सकृदुक्तं न गृह्णाति स्वयं वा न करोति यः यस्य सम्पुटिका नास्ति कुतः तस्य सुभाषितं। तस्य समीपे सुभाषितम् इत्युक्ते एकवारम् उक्तं न गृह्णाति स्वयं, एकवारं वदति चेत् वयं स्मरणे स्थापयामः चेत् सम्यक् एव भवति, परन्तु तथा न गृह्णामश्चेत् स्वयं वा न करोति यः, सम्पुटिका अपि नास्ति, टेबल् अपि नास्ति, तस्य कुतः तस्य सुभाषितम् इति वदति। सो वेर् इस् इट् इति वदति। अतः एव वयम् अत्र पुनः पुनः शृण्मः किल, मम अपि तथैव अस्ति, पुनः पुनः यदा वक्ष्यामि शिबिरेषु अपि स्थलेषु विविधस्थलेषु अपि यथा योग्यं तथा वक्तुम् अहमपि इच्छामि। किमर्थं चेत् एतदेव कारणमस्ति अत्र, कथञ्चित् सुभाषितं मया मनसि स्थापनीयम् इत्येव अस्ति, बुद्धौ इति। एवं कुतः तस्य सुभाषितम् इति अस्ति। अस्माकं सुभाषितगोष्ठी अपि तथैव कारणं, कथञ्चित् वयम् एतानि सुभाषितानि वयं ज्ञास्यामः। यस्य सम्पुटिका नास्ति कुतस्तस्य सुभाषितम्। अथ एकस्मिन् अहनि, इदानीं किम् अभवत्, एकस्मिन् अहनि इत्युक्ते एकस्मिन् दिने गोष्ठीसमये, इदानीम् अस्माकमपि गोष्ठी भवति, कश्चित् न आगच्छति चेत् एषः न आगतवान् अथवा एषः न आगतवती अद्य इति चिन्तयामः किल, तथैव एकस्मिन् अहनि गोष्ठीसमये चित्राङ्गः न आयातः। इत्युक्ते इदानीं चत्वारः सन्ति किल, चित्राङ्गः हरिणः न आयातः एकस्मिन् दिने गोष्ठीसमये। अथ ते अन्ये किं चिन्तयन्ति, व्याकुलीभूताः भवन्ति अन्ये, अय्यಯ್यो कथम् एषः न आगतः अद्य इति व्याकुलीभूताः परस्परं किं कुर्वन्ति, परस्परं जल्पितुम् आरब्धाः, इत्युक्ते वक्तुम् आरब्धाः परस्परं। कथं व्याकुलीभूतः इत्युक्ते अहो किमद्य सुहृत् इत्युक्ते मित्रं, किम् अद्य सुहृत् न समायातः इति वदन्ति। किम् अद्य सुहृत् न समायातः, किं सिंहादिभिः कुत्रापि व्यापादितः, मारितः मरणं प्राप्तः सः, किं सिंहादिभिः क्वापि व्यापादितः उत लुब्धकैः व्यापादितः, अथवा अनले इत्युक्ते अग्नौ, अनले प्रपतितः पतितः वा, गर्तविषमे, गर्ताविषमे इत्युक्ते गर्तः, सामान्यगर्तः अपि भवति, बहु अपायगर्तः अपि भवति, यत्र पुनः बहिः आगन्तुं न शक्नोति, ततः वा, विषमे गर्ताविषमे पतितः वा अथवा अग्नौ पतितः वा, नवतृणलौल्यात्, कदाचित् नवतृणलौल्यात् गर्त विषमः गर्तः भवति, तत् निर्माति तथा व्याधः लुब्धकः। एवं चिन्तयन्ति ते, अहो किमद्य सुहृत् न समायातः, किं सिंहादिभिः क्वापि व्यापादितः उत लुब्धकैः व्यापादितः।
अथवा अनले प्रपतितः अथवा गर्ताविषमे गर्तौ गर्ताविषमे वा पतितः नवतृणलौल्यात् तथा पतितः वा अथवा साधु इदमुच्यते स्वगृह उद्यानगते अपि स्निग्धैः पापं विशङ्क्यते मोहात् किमु दृष्ट बहु अपाय प्रतिभय कान्तार मध्यस्थे इति वदन्ति। इदानीं किं भवति अस्माकं प्रियजनः यदा भवति वयं प्रियजनं यदा चिन्तयामः तदा स्वगृह उद्याने अस्ति चेदपि वयं प्रियजनस्य सिग्नैः मित्रैः वयं किं चिन्तयामः अयो कथमस्ति सा कथमस्ति सः इति विशङ्क्य भावेन चिन्तयामः किल मोहात् इत्युक्ते भयभीतात् मोहात् विशङ्कचित्तः वयं पापं चिन्तयामः किम् अभवत् इति चिन्तयामः किल यदि स्वगृह उद्यानगते मित्रे एव सुहृदेव तथा चिन्तयामः चेत् किमु दृष्ट बहु अपाय प्रतिभयङ्कर वनमध्ये इति वदति सुभाषिते इत्युक्ते सम्यक् स्थलम् अस्ति चेदपि वयं चिन्तयामः मित्रविषये किल यत्र बहु अपायमस्ति वनमस्ति वनमध्ये मित्रं न पश्यामि चेत् कथमहं व्याकुलीभूतः भवामि इति वदति एषः पुनः अथ मन्तरकः वायसमाः एतत् लघुपतनः वदति एतत् सर्वम् इदानीं मन्तरकः वदति वायसम् आह इत्र वायसम् इत्युक्ते अर्थद्वयमस्ति वायसः इत्युक्ते मित्रः अपि मित्रमपि पुनः वायसः इत्युक्ते काकः अपि अर्थद्वयम् एकमेव पदम् अर्थद्वयमस्ति अथ मन्तरकः वायसमाः भो लघुपतनक अहं हिरण्यकश्च तावत् हम्म, आ, तावत् द्वौ अपि अशक्तौ तस्य अन्वेषणं कर्तुम् एतत् स्पष्टमस्ति किल मन्तरकस्य गमनं कथं भवति मन्दं मन्दं भवति हिरण्यकस्य गमनं कथं भवति मन्दं मन्दं भवति किल अतः द्वौ आवाम् अशक्तौ तस्य अन्वेषणं कर्तुं किमर्थं मन्दगतित्वात् कस्मात् कारणात् मन्दगतित्वात् इत्युक्ते मन्दगमनकारणात् अहं च हिरण्यकश्च तस्य अन्वेषणं कर्तुम् अत्र पश्यन्तु सरलं संस्कृतमस्ति अस्माकं सहायं भवति तत् अन्वेषणं कर्तुम् अशक्तौ इत्युक्ते न शक्तौ आवां कस्मात् कारणात् मन्दगतित्वात् तत् इत्युक्ते तस्मात् कारणात् गत्वा त्वम् अरण्यं शोधय अत्र पश्यन्तु अन्वेषणं शोधनम् एतत् सर्वम् अस्माकं ज्ञानवर्धनं भवति श्रुत्वा श्रुत्वा सरल संस्कृतज्ञानवर्धनं भवति इत्युक्ते शोधय शोधयतु इत्युक्ते शोधनं करोतु यदि कुत्रचित् तं जीवन्तं पश्यसि क्वचित् वने तं जीवन्तं पश्यसि तथा गत्वा शोधय अन्विष्य अन्वेषणं करोतु इति वदति तत् श्रुत्वा लघुपतनकः किं करोति नातिदूरे इत्युक्ते समीपे एव यावत् गच्छति तावत् पल्वलतीरे पल्वलतीरे चित्रांगः कूटपाशनियन्त्रितः तिष्ठति अत्र किञ्चित् अस्माकं शब्दस्य ज्ञानवर्धनाय किञ्चित् अत्रापि पश्यामः वयं बहु अपाये विपत्तियुक्ते प्रतिभये इत्युक्ते भययुक्ते कान्तारस्य इत्युक्ते वनस्य मध्यस्थः तत् वयं दृष्टवन्तः इदानीं मन्तरकः अत्र अस्ति अशक्तौ इत्युक्ते असमर्थौ शोधय इत्युक्ते अन्वेषय पल्वलतीरे इत्युक्ते
क्षुद्रसरस्तटे इति अस्ति, इत्युक्ते सरः भवति, तस्य तटं भवति। लघु, क्षुद्रसर इत्युक्ते लघु, पल्वलतीरे इत्युक्ते तादृश सरस्तटः भवति, तत्र कूटपाशनियन्त्रितः इत्युक्ते कूटपाशेन बद्धः। अकथयत् इत्युक्ते वदति स्म। कूटपाश कः निर्माति? व्याधः किल, लुब्धकः व्याधः निर्माति किल, पाशं निर्माति। यत्र हरिणः मृगः ते पतति, तादृशमृगः पतन्ति, नियन्त्रिताः भवन्ति। अतः अतः अत्र इदानीं कूटपाशनियन्त्रितः तिष्ठति। कः तिष्ठति? मित्रं, चित्रांगः हरिणः तिष्ठति। चित्रांगः तत्र तिष्ठति, तं दृष्ट्वा शोकव्याकुलितमनाः। इदानीं मित्रं यदा कष्टम् अनुभवति तदा अस्माकं शोकं भवति किल, दुःखं भवति। दुःखेन व्याकुलमनः अपि व्याकुलीभूतः भवति मनः। तादृशशोकव्याकुलितमनाः तं वदति स्म, तम् अवोचत्, भद्र इत्युक्ते हितं चिन्तयति, मङ्गलं चिन्तयति इति। भद्रं, भद्रम् इत्युक्ते मङ्गलं, मङ्गलं चिन्तयति इति मित्रस्य लक्षणं किल। भद्र किमिदम् इति। सो वयमपि, अस्माकमपि एवमेव भवति किल भाषा मध्ये, इत्युक्ते अत्र तु अमेरिकादेशे वाट्स् गोयिङ्ग् आन् इति वदति किल, किमिदं, वाट् हेपन्ड् इति, वाट् इस् दिस्, सिम्पल् सिम्पल्, वाट् इस् दिस्, किमिदं, तादृशभावः अति मुख्यमस्ति अस्माकम्। एतदपि वयम् उपयोगं कर्तुं शक्नुमः। किमिदं, अस्माकं भाषासु अपि तथैव भवति किल। चित्रांगो अपि वायसम् अवलोक्य, इदानीं चित्रांगः अपि लघुपतनकं पश्यति। वायसम् इत्युक्ते अत्र अर्थद्वयमस्ति, एकं तु काकः, द्वितीयं तु मित्रम्। अवलोक्य, दृष्ट्वा विशेषेण दुःखितमनाः भवति। इत्युक्ते बहुकालात् दृष्टम् इत्यपि एकं कारणं, पुनः विशेषेण दुःखितमनाः भवति। किं वदति? युक्तमेतत् अपि मन्दत्वम् आपन्नः नष्टः वशी वा अपि इष्टदर्शनात् प्रियेण प्राणिनां भूयः दुःखवेगः अधिकः भवेत्। इदानीम् अत्र किम् अर्थः कः इति पदानां वयं, मन्दत्वम् इत्युक्ते लघुत्वम्, आपन्नः प्राप्तः, नष्टः विनष्टः यदा भवति, इष्टदर्शनात्। इदानीं किं भवति, कदाचित् लघुत्वम् आपन्नः इत्युक्ते कष्टकालं भवति चेत्, अथवा नष्टः भवति चेत्, विनष्टः भवति चेत्, तदा किं भवति, इष्टजनदर्शनं यदा भवति, इत्युक्ते किम्, इष्टजनदर्शनम् इत्युक्ते किं, मित्रदर्शनं किल। मित्रदर्शनात् किं भवति, झटिति प्रथमं किं भवति, यदा कश्चित् कष्टकाले भवति तदा मित्रं दृष्ट्वा प्रथमं किम् आगच्छति, दुःखम् आगच्छति किल। कष्टावेगः, दुःखम् आवेगम् अधिकं भवति किल। पूर्वमेव कष्टकाले भवति चेत् मित्रदर्शनात् पुनः अतीव तत् वर्धते एव इति, अधिकः भवेत् इत्युक्ते वर्धते इति अर्थः अस्ति। एवम् अपि मन्दत्वमापन्नः नष्टः वा अपि भवति चेत् इष्टदर्शनात्, इष्टजनदर्शनात् प्रायेण प्राणिनां भूयः दुःख आवेगः अधिकः भवेत् इति अस्ति। एवं वदति। ततश्च बाष्पा बाष्पावसाने चित्रांगः लघुपतनकमाः, अत्रापि पश्यन्तु, बाष्पावसाने इति पश्यन्तु,
बाष्प अवसाने इत्युक्ते अश्रु विमोक्षण अनन्तरम् इत्यर्थः। प्रथमम् अश्रुं विमोचयति हरिणः, तदनन्तरम् इति बाष्पावसाने इति अस्ति। बाष्पावसाने चित्रांगः किं वदति? लघुपतनकं भो मित्र सञ्जातः अयं तावत् मम मृत्युः। इदानीम् अहम् अत्र नियन्त्रितः पाशबद्धः अस्मि, कष्टे अहम् अस्मि इदानीम्। अतः मम मृत्युः सञ्जातः इदानीम्। अयं मृत्युः तावत् इत्युक्ते इदानीम् इदानीम् इति तावत् इत्युक्ते प्रथमम् इदानीं मम मृत्युः सञ्जातः। तत्तु युक्तं सम्पन्नं यत् इत्युक्ते इदानीं यत् भवितव्यं तत् अभवत्। युक्तं सम्पन्नम् इत्युक्ते सम्यक् इदानीम् अभवत्। किं तत्? भवता दर्शनं, भवता सह मम दर्शनं, भवता सह मम दर्शनमेव सम्यक् अभवत् इदानीम्। एतत् दर्शनं सञ्जातं किल इदानीं? भवता सह मम दर्शनं सञ्जातम्, एतत् सम्यक् अभवत् इति। किमर्थं चेत् प्राण प्राणात्यये समुत्पन्ने यदि स्यात् मित्रदर्शनं तद् द्वाभ्यां सुखदं पश्चात् जीवितो वा अपि मृतस्य वा इति। इत्युक्ते अत्रापि पश्यामः वयं प्राणत्याग इत्युक्ते प्राणान्तकाले द्वयोः उभयोः सुखप्रदं भवति, सुखकारकं भवति इति अर्थः। किमर्थं चेत् तदनन्तरं कष्टकालानन्तरं मित्रदर्शनं भवति चेत् पश्चात् आप्षन् द्वयं भवति किल, जीवनं वा भवति मरणं वा भवति, उभयत्रापि सुखं भवति मित्रदर्शनानन्तरम् इति वदति। तत् द्वाभ्यां सुखदं पश्चात् जीवितोऽपि वा मृतस्य वा इति। तत् क्षन्तव्यं यत् मया, इदानीं कृपया क्षम्यताम्। तत् क्षन्तव्यं यत् मया प्रणयात् इत्युक्ते प्रीतिकारणात् यत् किमपि सम्यक् यदि न उक्तं चेत् मया तत् सर्वं क्षन्तव्यम् इति वदति एषः। तत् क्षन्तव्यं यत् मया प्रणयात् सुभाषितगोष्ठीषु अभिहितम्। यत् किमपि कष्टं सुभाषितम् इति मत्वा यदि भवतः वा भवत्याः वा कष्टं किमपि उक्तं चेत् तत् क्षन्तव्यम् इति वदति। पश्यतु अत्र ग्रन्थकारः सर्वमेतत् अस्माकं बोधनं करोति, पुनः एतत् वाक्यमपि स्थापयति। एतदेव किल मित्रस्य लक्षणं। तत् क्षन्तव्यं यन्मया प्रणयात् इत्युक्ते प्रीतिकारणात् यत् किमपि उक्तं सुभाषितगोष्ठीषु अभिहितम् इत्युक्ते उक्तं तत् क्षन्तव्यम्। तथा हिरण्यक मन्थरकौ, इदानीं हिरण्यकः मन्थरकौ मम वाक्यात् वाच्यौ इति वदति। अत्रापि वाच्यौ अज्ञानात् सम्पन्नं भवति दर्शनं अस्तु। वाच्यौ अज्ञानात् अज्ञानात् जानतः वापि दुरुक्तं यद् उदाहृतं तत् क्षन्तव्यं युवाभ्यां मे कृत्वा प्रीतिपरं मनः। अत्रैव अस्ति सुभाषितम्। एतस्य पदस्य अपि वयम् अत्र इतोपि सम्यक् रीत्या अत्र पश्यन्तु। क्षन्तव्यम् इत्युक्ते मर्षितव्यम् इति अर्थः अस्ति। प्रणयात् इत्युक्ते सुहृत् स्नेहकारणात् इति प्रणयात्। अभिहितम् इत्युक्ते उक्तं कथितं। यत् किमपि दुरुक्तम् अस्ति चेत् तदपि क्षन्तव्यम् इत्युक्ते कदाचित् दुर्वचनं भवेत्, प्रीतिकारणात् एव भवेत् आक्सिडेण्टल्लि इति, तदपि क्षन्तव्यम्। उदाहृतम् इत्युक्ते अभिहितं। प्रीतिपरम् इत्युक्ते स्नेहयुक्तं मनः, तादृशं मनः भवति कृत्वा इति भावः। एतदेव अत्र अस्ति। अज्ञानात् वा
ज्ञातः वा ज्ञानतः वा अज्ञानात् वा ज्ञानतः वा दुरुक्तं चेत् यत् उदाहृतं यदुक्तं तत् क्षन्तव्यं युवाभ्यां मे कृत्वा प्रीतिपरं मनः। इदानीं लघुपतनकम् एषः हरिणः वदति, चित्राङ्गः वदति, कृपया इदानीं हिरण्यक मन्तरक अत्र न किल, द्वौ अपि अत्र न किल, न स्तः अत्र, अतः तौ द्वौ मद्वाक्यात् वाच्यौ इत्युक्ते कृपया निवेदयतु, ताभ्यां निवेदयतु इति। सो दोस् हू आर् नाट् देर्, प्लीस् कम्युनिकेट् दिस् मेसेज् इति वाच्यौ। किं तत्, अहं सुभाषितगोष्ठीमध्ये आसं किल मित्रैः सह, अज्ञानात् वा ज्ञानतः वा किमपि दुरुक्तं यदुक्तं उदाहृतं तत् क्षन्तव्यं युवाभ्याम् इत्युक्ते द्वाभ्यां ताभ्याम् इति काकं प्रार्थयति। सो स्पष्टमस्ति किल भवतां सर्वेषाम्। इत्युक्ते इदानीं लघुपतनक शीघ्रम् आगच्छति, द्वौ द्वौ हिरण्यकमन्तरकौ मन्दगतौ किल, अतः न आगतवन्तौ द्वौ। अतः एव चित्राङ्गः वदति लघुपतनकं, कृपया भवानेव तत्र गत्वा वदतु, अं, कथंचित् यथा तौ मां क्षाम क्षामयतः तथा क्षन्तव्यं ताभ्याम् इति वदति, युवाभ्यां तत्क्षन्तव्यम् इति वदति। किमर्थम् इत्युक्ते मम प्रीतिपरं मनः कृत्वा मयि तथा मनः कृत्वा इति। कथं तौ मनः कृत्वा इत्युक्ते तादृश उत्तम उदार मनः चिन्तनं कृत्वा तथा कुर्वन्तु। तत् श्रुत्वा लघुपतनः किं वदति, भद्र, हे मङ्गल चिन्तक, भेतव्यं भेतव्यम् अस्मत् विदैः मित्रैः विद्यमानैः न भेतव्यम् इति वदति। सो यदा अस्मत् सदृशः मित्राणि सन्ति, अस्मत् विदैः मित्रैः विद्यमानाः विद्यमानाः जनाः अस्मत् सदृशाः यदा भवन्ति तदा न भेतव्यं त्वया इति वदति। न भेतव्यम् अस्मत् विदैः मित्रैः विद्यमानैः, तथा तादृशसमये न भेतव्यं, भयं मास्तु इति वदति। पश्यन्तु अत्र, इत्युक्ते यत्र भयभीतः भवति, पाशबद्धः भवति हरिणः मृगः, इदानीं मृत्युसमीपम् अहम् अस्मि इति वदति, तथापि काकः किं वदति, न भीतव्यम् इति। किमर्थं न भीतव्यम्, अस्मत् विदा जनाः, यत्र लघुपतनकः अस्ति, मन्तरकः अस्ति, पुनः हिरण्यकः अपि अस्ति, तादृश विद्यमानैः मित्रैः न भेतव्यम् इति। यावद् अहं द्रुततरं शीघ्रं हिरण्यकं गृहीत्वा आगच्छामि, अहं शीघ्रं गत्वा हिरण्यकं गृहीत्वा आगच्छामि। ते अपि, हिरण्यकः अपि उत्सुकः अस्ति, मन्त्रकः अपि उत्सुकः अस्ति, कुत्र अस्ति चित्राङ्गः इति अन्वेषणं कृत्वा, मित्रस्य अन्वेषणमपि भवति किल। अपरं ये सत्पुरुषाः भवन्ति ते व्यसने न व्याकुलत्वम् उपयान्ति। अत्र सत्पुरुषाः धीराः किं कुर्वन्ति, व्यसने कष्टकाले अपि भयं न प्राप्नुवन्ति, सुखकाले अपि अतीव न प्रहृष्यन्ति इति अस्ति किल। ते एव धीराः किल, व्याकुलत्वं न उपयान्ति इति अस्ति। इत्युक्ते समदुःखे सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ इति भगवद्गीतायाम् अपि अस्ति किल। तादृशः इति प्रेरयति एषः लघुपतनः। संपदि यस्य न हर्षः, विपदि विषादः, रणे च भीरुत्वं, तं भुवनत्रय तिलकं जनयति जननी सुतं विरलम् इति अस्ति। आहा। इत्युक्ते
अत्र अर्थः पश्यन्तु। अत्र श्लोकस्य अर्थः अत्र अस्मत् विदैः अस्मत् सदृशैः सत्पुरुषाः सज्जनाः व्यसने इत्युक्ते विपत्तौ विपत्तिकाले व्याकुलत्वं धैर्यशून्यत्वं व्याकुलत्वं नोपयान्ति विषादः शोकः भुवनत्रयतिलकम् इत्युक्ते त्रिलोकभूषणं भूषणं भवति। तिलकम् इत्युक्ते भूषणं किल। भुवनत्रयतिलकम् इत्युक्ते त्रिलोके अपि भूषणं भवति। कथं तत् इत्युक्ते एवं एतत् श्लोकं भवन्तः अपि सम्पदि इत्युक्ते यत्र सम्पत् भवति, यत्र अधिकम् अधिकं वृद्धिः सन्तोषकारकं सर्वं भवति, तत्र न हर्षः भवति। यस्य विपत्ति इत्युक्ते विपत्काले दुःखकाले विषादः न भवति, यस्य रणे च यस्य यस्य भीरुत्वं न भवति इत्युक्ते युद्धे यस्य भयं न भवति, तं तादृशमनुष्यं भुवनत्रयतिलकम् इत्युक्ते भूषणं लोकत्रये अपि भूषणं भवति। जनः तादृशपुरुषं वा मनुष्यं वा जननी सुतं विरलं जनयति इत्युक्ते माता वेरि रेर्लि विरलम् इत्युक्ते अति विरलं किल। सुतं तादृशजनं कथम् उद्भवति सः इत्युक्ते मनुष्याणां सहस्रेषु कश्चित् उद्भवति सः। कश्चित् कञ्चित् जनयति जननी तथा जनयति इति अस्ति श्लोकस्य तात्पर्यं। वयमपि एतत् अनुवदामः, भवन्तः अपि सर्वे वदन्तु अनुवदन्तु। इत्युक्ते अत्र कथमस्ति छन्दस् कथमस्ति सम्पदि यस्य न हर्षो विपदि विषादो रणे च न विषादो रणे च भीरुत्वं तं भुवनत्रय तिलकं जनयति जननी सुतं विरलं न जनम्। अस्तु केवलं वदामः सम्पदि यस्य न हर्षो विपदि विषादो रणे च भीरुत्वं तं भुवनत्रय तिलकं जनयति जननी सुतं विरलम् इति तथा कुर्मः। तर्हि कृपया भवन्तः अपि अनुवदन्तु। सम्पदि यस्य न हर्षः सम्पदि यस्य न हर्षः विपदि यस्य न विषादः विपदि यस्य न विषादः रणे च यस्य न भीरुत्वं रणे रणे यस्य न यस्य भीरुत्वं तं सुतं भुवनत्रयतिलकं तं सुतं भुवनत्रयतिलकं जननी जनयति विरलम्। जननी जननी जनयति विरलम्। इत्युक्ते कीदृशसुतः इत्युक्ते त्रैलोक्यभूषणयुक्तः इति अर्थः अस्ति। भुवनत्रयतिलकम् इत्युक्ते त्रैलोक्ये अपि। पुनः एकवारं कृपया अनुवदन्तु। सम्पदि यस्य न हर्षः सम्पदि सम्पदि यस्य न हर्षः विपदि यस्य न विषादः विपदि विपदि यस्य न विषादः रणे च यस्य न भीरुत्वं रणे रणे च यस्य न भीरुत्वं तं सुतं भुवनत्रयतिलकं तं तं सुतं सुतं भुवनत्रयतिलकं जननी जनयति विरलम्। जननी जनयति विरलम्। एवम् उक्त्वा लघुपतनकः चित्राङ्गम् आश्वासयति किल। इदानीं भयं मास्तु, पाशबद्धः मृत्युसमीपः अस्मि इति चित्राङ्गः दुःखितः भवति किल। एवम् उक्त्वा लघुपतनः चित्राङ्गम् आश्वासयति। आश्वास्य किं करोति लघुपतनकः? यत्र हिरण्यकः मन्तरकौ तत्र शीघ्रं गच्छति। यत्र हिरण्यकमन्तरकौ तिष्ठतः तिष्ठति तिष्ठतः तिष्ठन्ति तिष्ठतः तत्र गत्वा सर्वं चित्राङ्गपाशपतनं कथितवान्। कथं चित्राङ्गः पाशे बद्धः पाशे पतति पतनं पाशपतनं चित्राङ्गपाशपतनं कथितवान्। हिरण्यकं च चित्राङ्गपाशमोक्षणं प्रति कृतनिश्चयं पृष्ठम् आरोप्य
भूयोऽपि सत्वरं चित्राङ्गसमीपे गतः। यत्र हिरण्यकः भवति तत्र उपायः भवति इति भवन्तः जानन्ति किल। स्मार्ट् हिरण्यकः सः। हिरण्यकः च चित्राङ्गपाशमोक्षणं प्रति कृतनिश्चयम् इत्युक्ते उपायं करोति, निश्चयं करोति, कृतनिश्चयं करोति इत्युक्ते तत्र इदानीं दृढनिश्चयं यत्र भवति, कथञ्चित् पाशविमोक्षणं कुर्मः। मित्राणां तदेव किल, यत्र कष्टं भवति कथं कष्टस्य विमोचनं करोमि इत्येव चिन्तयन्ति किल। एवं हिरण्यकं च चित्राङ्गपाशविमोक्षणं प्रति कृतनिश्चयं पृष्ठम् आरोप्य भूयोऽपि सत्वरम् इत्युक्ते शीघ्रं चित्राङ्गसमीपे गतः। इदानीं ते सर्वे अपि चित्राङ्गसमीपे गतः। सोऽपि सोऽपि मूषकम् आलोक्य, इदानीं चित्राङ्गः अपि हिरण्यकः, मूषकः इत्युक्ते हिरण्यकम् आलोक्य किञ्चित् जीविताशा पुनः तया जीविताशया किञ्चित् संश्लिष्टः आहा इत्युक्ते आलिङ्ग्य आहा आपन्नाशाय विबुधैः कर्तव्याः सुहृदः अमलाः न तरति आपदं कश्चित् यो अत्र मित्रविवर्जितः। अत्र एतदपि अत्र सम्यक् रीत्या वयम् एकैकं पदम् अत्र पश्यामः। अत्र पश्यन्तु। सत्वरं जीविताशया संहृष्टः इत्युक्ते सञ्जातहर्षः सुप्रसन्नः सन् विबुधैः इत्युक्ते विद्वद्भिः इति अर्थः। आपन्नाशाय विपत्ति निवारणाय, यथा आपत् कष्टं भवति तत् नाशाय, विपत् नाशाय अमलाः निर्व्याजाः सुहृदः कर्तव्यः। इदानीं मित्रप्राप्तिः, मित्रलाभः किमर्थं, मित्राणां मित्रत्वं सुहृद् किमर्थं कर्तव्यं चेत् आपत् नाशाय, यदा आपत्कालः भवति तदा विनाशं कर्तुं विबुधैः कर्तव्याः सुहृदः अमलाः। उत्तमजनानां मैत्री किमर्थं कुर्वन्ति लोके इत्युक्ते यत्र आपत् भवति, कष्टकालं भवति तत् नाशार्थं कुर्वन्ति। न तरति आपदं कश्चित् यो अत्र मित्रविवर्जितः। यदि न तरति आपदं, यदि मित्रविवर्जितः भवति जनः, तत्र किं भवति, तस्य आपदं न तरति इति अस्ति। कश्चित् यः अत्र मित्रविवर्जितः भवति तत्र आपदं न करोति, यत्र मित्रसहितः भवति तत्र सः आपदं तरति इति सुभाषितमस्ति। कृपया तत् वदतु, अनुवदन्तु। आपन्नाशाय विबुधैः आपन्नाशाय विबुधैः कर्तव्याः सुहृदोमलाः कर्तव्याः सुहृदोमलाः न तरत्यापदं कश्चित् न तरत्यापदं कश्चित् यो अत्र मित्रविवर्जितः यो अत्र मित्रविवर्जितः। पुनर्मिलामः मङ्गलेन। कश्चित् वदति मङ्गलश्लोकं। सर्वे भवन्तु सुखिनः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः। हरि ओम्। नमो नमः। धन्यवादः।